ఓం అస్య శ్రీ ఆదిత్య కవచ స్తోత్ర महामन्त्रस्य अगस्यो भगवान् ऋषिः अनुष्टप्तः आदित्यो देवता श्रीं बीजं नीं शक्तिः सुकीलकं मम आदित्य प्रसादसिद्ध्यर्थे जपे विनियोगः ध्यानं जपकुसुमसङ्काशं द्विभुजं पद्महस्तकम् सिन्दूराम्बरमाल्यं च रक्तगन्धानुलेपनं माणिक्यरत्नखचित सर्वाभरणभूषितं सप्तस्वरवाहन्तु मेरुं चैव प्रदक्षिणं देवासुरवरध्वन्यं गृणिभिः परिसेवितं ध्यायेत् पठेत् सुवर्णाभां सूर्यस्य कवचं मुदा गृणं पातु शिरोदेशे सूर्यः पातु ललाटकम् आदित्यो लोचने पातु श्रुति पातु दिवाकर घ्राणं पातु सदा भानुः मुखं पातु सदा रविः जिह्वं पातु जगन्नेत्र कण्ठं पातु विभावसु स्कन्दौ गृहपतिः पातु भुजौ पातु प्रभाकरः कराब्जौ करः पातु हृदयं पातु भानुमान् मध्यं पातु सुसप्तासो नाभिं पातु सनभो मणिः द्वादशात्मा कटिं पातु सविता पातु सखिनी ऊरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घमे पातु मार्ताण्डो गुल्बौ पातु त्विषम्पतिः पादौ दिनमणिः पातु मित्रोऽखिलं वपुः आदित्यकवचं पुण्यमवेच्यं वज्रसन्निभं सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः आदित्याय नमो नमः।